कदाचन व्रजशिशुभिः समं भवान् वनाशने विहितमतिः प्रगेतरां समावृतो बहुतरवत्समण्डलैः स ते मनैर्निरगमदीशजेमनैः विनिर्यतस्तव चरणाम्बुजद्वयात् उदञ्चितं त्रिभुवनपावनं रजः महर्षयः पुलकधरैः कळेबरैः उदूहिरे धृतभवदीक्षणोत्सवाः प्रचारयत्यविरलशाद्वले तले पशून् विभो भवति समं कुमारकैः अघासुरोऽन्यरुणदघाय वर्तनीं भयानकः सपदि शयानकाकृतिः महाचलप्रतिमतनोर्गुहानिभप्रसारितत्प्रथितमुखस्य कानने मुखोदरं विहरणकौतुकाद्गताः कुमारकः किमपि विदूरगे त्वयि प्रमादतः प्रविशति पन्नगोदरं क्वथत्तनौ पशुपकुले स वात्सके विदन्निदं त्वमपि विवेशितः प्रभो सुहृज्जनं विशरणमाशु रक्षितुं गलोदरे विपुलितवर्ष्मणा त्वया महोरगे लुठति निरुद्धमारुते द्रुतं भवान् विदलितकण्ठमण्डलो विमोचयन् पशुपशून् विनिर्ययौ क्षणं दिवि त्वदुपगमार्थमास्थितं महासुरप्रभवमहो महो महत् विनिर्गते त्वयि तु निलीनमञ्जसा नभस्थलेन नृतुरतो जगुःसुराः सविस्मयैः कमलभवादिभिः सुरैः अनुद्रुतस्तदनुगतः कुमारकैः दिने पुनस्तरुणदशामुपेयुषि स्वकैर्भवानतनुत भोजनोत्सवं विषाणिकामपि मुरळीं नितम्बके निवेशयन् कवलधरः कराम्बुजे प्रहासयन् कलवचनैः कुमारकान् बुभोजितत्रिदशगणैर्मुदानुतः सुखाशनन्त्विह तव गोपमण्डले मखाशनात् प्रियमिव देवमण्डले इति स्तुतस्त्रिदशवरैर्जगत्पते मरुत्पुरे निलयगदात् प्रपाहि माम्। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते।